वन्देवेह कर्माणि जिजीविषेत्सतको समाः एवं त्वयि नान्यते तोऽस्ति न कर्म लिप्यते नरे असृजानामते लोका अन्धेन तमसा वृताः तांसे प्रेत्यापि गच्छन्ति जे केचात्महनो जनाः अनेजदेकं मनसो जवीयो नैन देवा आप्नुवन् पूर्वमरिसत तथावतो ज्ञानतेति तिष्ठतस्मिन्नपो मातरिस्वा दधाति तदेजति तन्नैजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य वाच्यतः तस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विचिकित्सति तस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहः कः शोक एकत्वमनुपश्यतः समजगात् सुक्रमकायमप्रणमस्नाविरग्नो शुद्धमपापविद्धम् कविर्मनीखी परिभूः स्वयम्भूर्जाथा तथ्यतोऽर्थान्व्यददात् शाश्वतीभ्यः समाभ्यः अन्धन्तमः प्रविशन्ति ते सम्भूतिमुपासते ततो भूय इव ते तमोज उसम्भूत्या गुणताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणाञ्जेन सद्वितचक्षिरे सम्भूतिं च विनाशं च सद्वेदो भयगोंसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते अन्धन्तमः प्रविशन्ति ते विद्यामुपासते ततो भूय इव ते तमोज विद्याया गुरताः अन्यदेवाहुर्विद्याया अन्यदाहुरविद्यायाः इति शुश्रुमधीराणाञ्जेन तद्विचक्षिरे विद्यां च सद्वेदो भयगुंसः अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते वायुरनिलममृतमथेदं भस्मान्तको शरीरम् ॐ ततो स्मर विवे स्मर वेदस्मर अग्नेन यसुपधाराये अस्मान् विश्वानि देव वयुनानि विद्वान् सूर्योऽध्यस्मचूराणमेनो भूयिष्ठान्तेन मग्निं विधेम हिरण्मयेन पात्रेण सत्यस्यापीतं मुखं जोषावादिते मुरुगः सोऽसावहम् ॐ ब्रह्मा